अस्य श्रीशिवहृदयस्तोत्रमहामन्त्रस्य वामदेव ऋषिः पञ्चैच्छन्दः श्रीसाम्ब सदाशिवदेवता ॐ बीजं नमः। शक्तिः शिवायेति कीलकं मम चतुर्वर्गफलाप्तये श्रीसाम्ब सदाशिवहृदयमन्त्र जपे विनियोगः। ऋष्यादिन्यासः वामदेव ऋषिभ्यो नमः। शिरसि पञ्चैच्छन्दसे नमः। मुखे श्रीसाम्ब सदाशिवाय देवतायै नमः। हृदि ॐ बीजाय नमः। गुह्ये नमः। शक्तये नमः। पादयोः शिवायेति कीलकाय नमः। नाभौ विनियोगाय नमः। इति करसम्पुटे करन्यासः। ॐ सदाशिवाय अङ्गुष्ठाभ्यां नमः। नं गङ्गाधराय तर्जनीभ्यां नमः। मं मृत्युञ्जयाय मध्यमाभ्यां नमः। सिं शूलपाणये अनामिकाभ्यां नमः। वां पिनाकपाणये कनिष्ठिकाभ्यां नमः। यं उमापतये करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ सदाशिवाय हृदयाय नमः। नं गङ्गाधराय शिरसे स्वाहा। मं मृत्युञ्जयाय शिखाय वषट्। सिं शूलपाणये कवचाय हुं। वां पिनाकपाणये नेत्रत्रयाय औषट्। यं उमापतये अस्त्राय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानं वामां कन्यस्तवामेतर करकमलयास्तथा वामहस्ता न्यस्ता रक्तोत्पलायः। स्तनपरिविलसद्वा महस्तप्रियायाः। सर्वाकल्पाभिरामो धृतपरशुः मृगाभीष्टदः काञ्चनाभः। ध्येयः पद्मासनस्थः स्मरललितवपुः सम्पदे पार्वतीशः। ॐ प्रणवो मे शिरः पातु मायाबीजं शिखां मम। प्रासादो हृदयं पातु नामो नाभिं सदावतु। लिङ्गं मे शिवः पायादष्टान्नं सर्वसन्धिषु। ध्रुवः पादयुगं पातु कटिं माया सदावतु। नमः शिवाय कण्ठं मे शिरो माया सदावतु। शक्त्याष्टान्नः सदा पायादापादतलमस्तकम्। सर्वदिक्षु च वर्णव्याहृत्पञ्चार्णः पापनाशनः। वाग्बीजपूर्वः पञ्चार्णो वाचां सिद्धिं प्रयच्छतु। लक्ष्मीं दिशतु लक्ष्यार्धः कामाद्यकाममिच्छतु। परापूर्वस्तु पञ्चार्णः परलोकं प्रयच्छतु। मोक्षं दिशतु ताराद्यः केवलं सर्वदावतु।
त्र्यक्षरी सहितः शम्भुः त्रिदिवं सम्प्रयच्छतु सौभाग्यविद्यासहितः सौभाग्यं मे प्रयच्छतु षोडशी सम्पुटतः शम्भुः सर्वदा मां प्ररक्षतु एवं द्वादशभेदानि विद्यायाः सर्वदावतु सर्वमन्त्रस्वरूपश्च शिवः पायन्निरन्तरं यन्त्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणे वामे गणपतिः पातु श्रीदुर्गा पुरतोऽवतु क्षेत्रपालः पश्चिमे तु सदा पातु सरस्वती आधारशक्तिः कालाग्निरुद्रो माण्डूकसंज्ञितः आदिकूर्मो वराहश्च अनन्तः पृथिवी तथा एतान् पातु पीठाधः स्थिताः सर्वत्र देवताः महार्णवे जलमये मां पायात् अमृतार्णवः रत्नद्वीपे च मां पातु सप्तद्वीपेश्वरः तथा हिमगिरिः पातु गिरिकाननभूमिषु मां पातु नन्दनोद्यानं वापिकोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसहेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलं गृहं मे पातु देवस्य रत्ननिर्मितमण्डपम् आसने शयने चैव रत्नसिंहासनं तथा धर्मं ज्ञानं च वैराग्यमैश्वर्यं चानुगच्छतु अधा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा अधा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा मूलं विद्या तथा कन्दो नालं पद्मं च रक्षतु पत्राणि मां सदा पातु केसराः कर्णिकावतु मण्डलेषु च मां पातु सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातु अन्तरात्मान्तरात्मकम् पातु मां परमात्मापि ज्ञानात्मा परिरक्षतु वामा ज्येष्ठा तथा श्रेष्ठा रौद्री काली तथैव च कलपूर्वा विकर्णी बलपूर्वा तथैव च बलप्रमथनी चापि सर्वभूतदमन्यथा मनोन्मनी च नवमी एता मां पातु देवता योगपीठः सदा पातु शिवस्य परमस्य मे श्रीशिवो मस्तकं पातु ब्रह्मरन्ध्रमुमावतु हृदयं हृदयं पातु शिरः पातु शिरो मम शिखां शिखा सदा पातु कवचं कवचोऽवतु नेत्रत्रयं पातु हस्तौ अस्त्रं च रक्षतु ललाटं पातु हृल्लेखा गगनं नासिकावतु राकागण्डयुगं पातु ओष्ठौ पातु कराळिकः जिह्वां पातु महेश्वासो गायत्रीमुखमण्डलं तालूमूलं तु सावित्री जिह्वामूलं सरस्वती वृषध्वजः पातु कण्ठं क्षेत्रपालो भुजं मम चण्डीश्वरः पातु वक्षो दुर्गा कुक्षिं सदावतु स्कन्दो नाभिं सदा पातु नन्दी पातु कटिद्वयं
पार्श्वविघ्नेश्वरः पातु सेनापतिर्वलिम् ब्राह्मीलिङ्गं सदा पाय दशताङ्गादिभैरवाः रुरुभैरवयुक्ता च गुदं पायान्महेश्वरः चण्डयुक्ता च कौमारी चोरुयुग्मं च रक्षतु वैष्णवी क्रोधसंयुक्ता जानुयुग्मं सदावतु उन्मत्तयुक्ता वाराही जङ्घायुग्मं प्ररक्षतु कपालयुक्ता माहेन्द्री गुल्फो मे परिरक्षतु चामुण्डा भीषणयुता पादपृष्ठे सदावतु संहारेण युता लक्ष्मी रक्षेत्पादतले उभे पृथगष्टौ मातरस्तु नखान् रक्षन्तु सर्वदा रक्षन्तु रोमकूपाणि असिताङ्गादिभैरवाः वज्रहस्तं च मां पायादिन्द्रः पूर्वे च सर्वदा आग्नेयां दिश मां पातु शक्तिहस्तो नलो महान् दण्डहस्तोऽयमः पातु दक्षिणादिशि सर्वदा निवृत्तिः खड्गहस्तश्च नैऋत्यां दिशि रक्षतु प्रतीच्यां वरुणः पातु पाशहस्तश्च मां सदा वायव्यां दिशि मां पातु ध्वजहस्तः सदा गतिः ऊदीच्यान्तु कुबेरस्तु गदाहस्तः प्रतापवान् शूलपाणिः शिवः पायात् ईशान्यां दिशि मां सदा कमण्डलुधरो ब्रह्मा ऊर्ध्वं मा परिरक्षतु अधस्ताद्विष्णुरव्यक्तश्च चक्रपाणिः सदावतु ॐ ह्रौं ईशानो मे शिरः पायात् ॐ ह्रैं मुखं तत्पुरुषोऽवतु ॐ ह्रूं अघोरो हृदयं पातु ॐ ह्रीं वामदेवस्तु गुह्यकम् ॐ ह्रां सद्यो जातस्तु मे पादौ ॐ ह्रां सद्यो जातस्तु मे पादौ ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः पातु मे शिखाम् अनुक्तमपि यस्थानं तत्सर्वं शङ्करोऽवतु इति मे कथितं नन्दिन् शिवस्य हृदयं परं मन्त्रयन्त्रस्तदेवानां रक्षणात्मकमद्भुतं सहस्रावर्तनात् सिद्धिं प्राप्नुयान्मन्त्रवित्तमः शिवस्य हृदयेनैव नित्यं सप्ताभिमन्त्रितं तोयं पीत्वाप्सितां सिद्धिं मण्डला लभते नरः वन्ध्यापुत्रवती भूयात् रोगी रोगात् विमुच्यते चन्द्रसूर्यग्रहे नन्द्यां नाभिमात्रोदके स्थितः मोक्षान्तं प्रजेपेद्भक्त्या सर्वसिद्धीश्वरो भवेत् रुद्रसंख्या जपाद्रोगी निरोगी जयत्क्षणात् उपोषितप्रदोष च श्रावण्यां सोमवासरे शिवं सम्पूज्य यत्नेन हृदयं तत्परो जपेत् ऋतुमेषु च रोगेषु वातपित्तज्वरेषु च त्रिसप्तमन्त्रितं तोयं पीत्वारोग्यमवाप्नुयात् नित्यमष्टोत्तरं शतं शिवस्य हृदयं जपेत् मण्डलाल्लभते नन्दिन् सिद्धिदं नात्र संशयः किं बहुक्तेन नन्दीश
शिवस्य हृदयस्य च जपित्वा तु महेशस्य वाहनत्वमवाप्स्यसि। अस्य श्रीशिवहृदयस्तोत्रमहामन्त्रस्य वामदेव ऋषिः पञ्चैच्छन्दः श्रीसाम्ब सदाशिवदेवता ॐ बीजं नमः। शक्तिः शिवायेति कीलकं मम चतुर्वर्गफलाप्तये श्रीसाम्ब सदाशिवहृदयमन्त्र जपे विनियोगः। ऋष्यादिन्यासः वामदेव ऋषिभ्यो नमः। शिरसि पङ्क्त्यै छन्दसे नमः। मुखे श्रीसाम्ब सदाशिवाय देवतायै नमः। हृदि ॐ बीजाय नमः। गुह्ये नमः। शक्तये नमः पादयोः शिवायेति कीलकाय नमः। नाभौ विनियोगाय नमः। इति करसम्पुटे करन्यासः। ॐ सदाशिवाय अङ्गुष्ठाभ्यां नमः। नं गङ्गाधराय तर्जनीभ्यां नमः। मं मृत्युञ्जयाय मध्यमाभ्यां नमः। सिं शूलपाणये अनामिकाभ्यां नमः। वां पिनाकपाणये कनिष्ठिकाभ्यां नमः। यं उमापतये करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ सदाशिवाय हृदयाय नमः। नं गङ्गाधराय शिरसे स्वाहा। मं मृत्युञ्जयाय शिखाय वषट्। सिं शूलपाणये कवचाय हुं। वां पिनाकपाणये नेत्रत्रयाय औषट्। यं उमापतये अस्त्राय फट्। भूर्भुवस्वरोमिति दिग्बन्धः। ध्यानम् वामां कन्यस्तवामेतर करकमलयास्तथा वामहस्ता न्यस्ता रक्तोत्पलायः। स्तनपरिविलसद्वा महस्तप्रियायाः। सर्वाकल्पाभिरामो धृतपरशुः मृगाभीष्टदः काञ्चनाभः। ध्येयः पद्मासनस्थः स्मरललितवपुः सम्पदे पार्वतीशः। ॐ प्रणवो मे शिरः पातु मायाबीजं शिखां मम। प्रासादो हृदयं पातु नामो नाभिं सदावतु। लिङ्गं मे शिवः पायादष्टान्नं सर्वसन्धिषु। ध्रुवः पादयुगं पातु कटिं माया सदावतु। नमः शिवाय कण्ठं मे शिरो माया सदावतु। शक्त्याष्टान्नः सदा पायादापादतलमस्तकम्। सर्वदिक्षु च वर्णव्याहृत्पञ्चार्णः पापनाशनः। वाग्बीजपूर्वः पञ्चार्णो वाचां सिद्धिं प्रयच्छतु। लक्ष्मीं दिशतु लक्ष्यार्धः कामाद्य काममिच्छतु।
परापूर्वस्तु पञ्चार्णः परलोकं प्रयच्छतु मोक्षं दिशतु ताराद्यः केवलं सर्वदावतु त्र्यक्षरी सहितः शम्भुः त्रिदिवं सम्प्रयच्छतु सौभाग्यविद्यासहितः सौभाग्यं मे प्रयच्छतु षोडशी सम्पुटतः शम्भुः सर्वदा मां प्ररक्षतु एवं द्वादशभेदानि विद्यायाः सर्वदावतु सर्वमन्त्रस्वरूपश्च शिवः पायन्निरन्तरं यन्त्ररूपः शिवः पातु सर्वकालं महेश्वरः शिवस्य पीठं मां पातु गुरुपीठस्य दक्षिणे वामे गणपतिः पातु श्रीदुर्गापुरतोऽवतु क्षेत्रपालः पश्चिमे तु सदा पातु सरस्वती आधारशक्तिः कालाग्निरुद्रो माण्डूकसंज्ञितः आदिकूर्मो वराहश्च अनन्तः पृथिवी तथा एतान् मां पातु पीठाधः स्थिताः सर्वत्र देवताः महार्णवे जलमये मां पायात् अमृतार्णवः रत्नद्वीपे च मां पातु सप्तद्वीपेश्वरः तथा हिमगिरिः पातु गिरिकाननभूमिषु मां पातु नन्दनोद्यानं वापिकोद्यानभूमिषु कल्पवृक्षः सदा पातु मम कल्पसहेतुषु भूमौ मां पातु सर्वत्र सर्वदा मणिभूतलं गृहं मे पातु देवस्य रत्ननिर्मितमण्डपम् आसने शयने चैव रत्नसिंहासनं तथा धर्मं ज्ञानं च वैराग्यमैश्वर्यं चानुगच्छतु अधा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा अधा ज्ञानमवैराग्यमनैश्वर्यं च नश्यतु सत्त्वरजस्त्वमश्चैव गुणान् रक्षन्तु सर्वदा मूलं विद्या तथा कन्दो नालं पद्मं च रक्षतु पत्राणि मां सदा पातु केसराः कर्णिकावतु मण्डलेषु च मां पातु सोमसूर्याग्निमण्डलम् आत्मात्मानं सदा पातु अन्तरात्मान्तरात्मकम् पातु मां परमात्मापि ज्ञानात्मा परिरक्षतु वामा ज्येष्ठा तथा श्रेष्ठा रौद्री काली तथैव च कलपूर्वा विकर्णी बलपूर्वा तथैव च बलप्रमथनी चापि सर्वभूतदमन्यथा मनोन्मनी च नवमी एता मां पातु देवता योगपीठः सदा पातु शिवस्य परमस्य मे श्रीशिवो मस्तकं पातु ब्रह्मरन्ध्रमुमावतु हृदयं हृदयं पातु शिरः पातु शिरो मम शिखां शिखा सदा पातु कवचं कवचोऽवतु नेत्रत्रयं पातु हस्तौ अस्त्रं च रक्षतु ललाटं पातु हृल्लेखा गगनं नासिकावतु राकागण्डयुगं पातु ओष्ठौ पातु कराळिकः जिह्वां पातु महेश्वासो गायत्रीमुखमण्डलं तालूमूलं तु सावित्री जिह्वामूलं सरस्वती
वृषध्वजः पातु कण्ठं क्षेत्रपालो भुजं मम चण्डीश्वरः पातु वक्षो दुर्गा कुक्षिं सदावतु स्कन्दो नाभिं सदा पातु नन्दी पातु कटिद्वयं पार्श्वविघ्नेश्वरः पातु पातु सेनापतिर्वलिं ब्राह्मीलिङ्गं सदा पाय दशताङ्गादिभैरवाः रुरुभैरवयुक्ता च गुदं पायान्महेश्वरः चण्डयुक्ता च कौमारी चोरुयुग्मं च रक्षतु वैष्णवी क्रोधसंयुक्ता जानुयुग्मं सदावतु उन्मत्तयुक्ता वाराही जङ्घायुग्मं प्ररक्षतु कपालयुक्ता माहेन्द्री गुल्फो मे परिरक्षतु चामुण्डा भीषणयुता पादपृष्ठे सदावतु संहारेण युता लक्ष्मी रक्षेत्पादतले उभे पृथगष्टौ मातरस्तु नखान् रक्षन्तु सर्वदा रक्षन्तु रोमकूपाणि असिताङ्गादिभैरवाः वज्रहस्तं च मां पायादिन्द्रः पूर्वे च सर्वदा आग्नेयां दिश मां पातु शक्तिहस्तो नलो महान् दण्डहस्तोऽयमः पातु दक्षिणादिशि सर्वदा निवृत्तिः खड्गहस्तश्च नैऋत्यां दिशि रक्षतु प्रतीच्यां वरुणः पातु पाशहस्तश्च मां सदा वायव्यां दिशि मां पातु ध्वजहस्तः सदा गतिः ऊदीच्यान्तु कुबेरस्तु गदाहस्तः प्रतापवान् शूलपाणिः शिवः पायात् ईशान्यां दिशि मां सदा कमण्डलुधरो ब्रह्मा ऊर्ध्वं मा परिरक्षतु अधस्ताद्विष्णुरव्यक्तश्च चक्रपाणिः सदावतु ॐ ह्रौं ईशानो मे शिरः पायात् ॐ ह्रैं मुखं तत्पुरुषोऽवतु ॐ ह्रूं अघोरो हृदयं पातु ॐ ह्रीं वामदेवस्तु गुह्यकम् ॐ ह्रां सद्यो जातस्तु मे पादौ ॐ ह्रां सद्यो जातस्तु मे पादौ ॐ ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः पातु मे शिखाम् अनुक्तमपि यस्थानं तत्सर्वं शङ्करोऽवतु इति मे कथितं नन्दिन् शिवस्य हृदयं परं मन्त्रयन्त्रस्तदेवानां रक्षणात्मकमद्भुतं सहस्रावर्तनात् सिद्धिं प्राप्नुयान्मन्त्रवित्तमः शिवस्य हृदयेनैव नित्यं सप्ताभिमन्त्रितं तोयं पीत्वाप्सितां सिद्धिं मण्डला लभते नरः वन्ध्यापुत्रवती भूयात् रोगी रोगात् विमुच्यते चन्द्रसूर्यग्रहे नन्द्यां नाभिमात्रोदके स्थितः मोक्षान्तं प्रजेपेद्भक्त्या सर्वसिद्धीश्वरो भवेत् रुद्रसंख्या जपाद्रोगी निरोगी जयत्क्षणात् उपोषितप्रदोष च श्रावण्यां सोमवासरे शिवं सम्पूज्य यत्नेन हृदयं तत्परो जपेत् ऋतुमेषु च रोगेषु वातपित्तज्वरेषु च त्रिसप्तमन्त्रितं तोयं
पीत्वारोग्यमवाप्नुयात् नित्यमष्टोत्तरं शतं शिवस्य हृदयं जपेत् मण्डलाल्लभते नन्दिन् सिद्धिदं नात्र संशयः किं बहुक्तेन नन्दीश शिवस्य हृदयस्य च जपित्वा तु महेशस्य वाहनत्वमवाप्स्यसि इति श्रीलिङ्गपुराणे उत्तरभागे वामदेवनन्दीश्वरसंवादे शिवहृदयस्तोत्रनिरूपणं नाम 68तमोऽध्यायः समाप्तः।